निश्चयेन तत्र स्थितिः स्यात् इति। केचन अलङ्कारान् उपेक्षामेव कुर्वन्ति, न अपेक्षन्ते इति वदन्ति, किन्तु मम्मटः वस्तुतः समन्वयवादी आचार्यः भवति। तेन पूर्वाचार्याणां सर्वमपि दृष्ट्वा तत्र तेषु लक्षणेषु किं किं विशिष्टमासीत् इति सर्वं तेन सम्यक् अधीतं ज्ञातं। तदुत्तरम् एतत् विलक्षणं लक्षणं प्रस्तुतं। तर्हि अत्र किम् उच्यते तेन सम्यक्तया पश्यामः तर्हि आदौ अत्र तत्पदं वर्तते। तत्पदस्य काव्यमिति अर्थं भवन्तः जानन्ति, किन्तु तत्पदस्य के अर्थाः भवन्ति गतकार्यशालायां भवन्तः श्रुतवन्तः, ये आसन्। सूचयन्तु। जितेन्द्रः, पूजा, आयुष, सञ्जय वदतु। एतावत् शीघ्रं विस्मरन्ति। तत्पदस्य त्रयः अर्थाः उक्ताः। इदानीं वदन्तु, स्मरन्ति वा? अभी पिछली कार्यशाला में पढ़ के आए ना? न अथपदस्य अर्थः वदति। एतत् ज्ञातव्यम् अस्माभिः। तत्पदस्यापि त्रयः अर्थाः भवन्ति। इत्युक्ते पूर्व अथवा प्रक्रान्तपरामर्शः। भवन्तः प्रयोगं कुर्वन्ति, किन्तु तत्र शास्त्रे किम् उच्यते इति न जानन्ति। अनुभूतपदार्थविषये यदा वदामः चेदपि तत्पदार्थस्य तत्शब्दस्य प्रयोगं कुर्मः, इतोपि प्रसिद्धार्थः। इदानीं स्मर्यते? ये पूर्वं पठितवन्तः। अस्तु, पश्यन्तु। पूर्वपरामर्शः नाम किम्? भवन्तः हिन्दीभाषायामपि प्रयोगं कुर्वन्ति। यथा शास्त्रार्थ कौशल कार्यशाला आरंभ हो गई है, उसमें हम आज काव्य लक्षण पढ़ेंगे। इदानीं उसमें इति उक्तं भवति। उसमें इत्युक्ते किम्? इदानीं पूर्वस्मिन् वाक्ये भवन्तः उक्तवन्तः शास्त्रार्थ कौशल प्रशिक्षण कार्यशाला, तस्यैव ग्रहणं भवति न? एवं तु न भवति यत् दीक्षान्त समारोहस्य ग्रहणं स्यात् वा अन्यस्य कार्यक्रमस्य, न भवति। वयं वदामः आयुष कक्षा में पीछे बैठा है, वह अभी उठकर बाहर जाएगा। अत्र वह इति संस्कृतेन वदामः, सः अधुना बहिर्गच्छति, तर्हि अत्र सः इति पदेन तस्यैव ग्रहणं भवति न तु जितेन्द्रस्य भवति। तर्हि पूर्वपरामर्शः, यत् पूर्वम् उक्तं, यत् प्रक्रान्तमस्ति, यत् प्रसंगानुसारं प्रचलति। कठिनं नास्ति न माधुरी? सरल है ना? जो पहले चल रहा है, जो पहले सूचना देना नहीं, जो प्रकरण पहले से चल रहा है, जिस प्रसंगों में हम चर्चा कर रहे हैं, आगे उस पदार्थ का नामोल्लेख किए बिना तत्पद से उसको बोधित किया जाता है। तो वहाँ पे तत्पद से आप किसका ग्रहण करेंगे? जिसका पूर्व में प्रसंग चल रहा था, जो प्रक्रांत है, जो उपस्थित है। आप बोलते हैं ना प्रकृत, प्रस्तुत, है ना? तो ऐसा नहीं कि अभी हम काव्य शास्त्र की बात करें, आप एकदम धर्मशास्त्र में पहुंच जाएंगे, ऐसे नहीं ना। तो अभी मम्मट भी जो कह रहे हैं, विश्वनाथ भी जो कह रहे हैं, तो पहले काव्य पद की चर्चा कर चुके हैं, काव्य पदार्थ क्या है वो बता चुके हैं। और उसके बाद में सीधे अगर बोलते हैं तददोषौ, तो आपको कोई भ्रांति नहीं होनी चाहिए कि यहाँ पे तत्पद से हम किसका ग्रहण करें, है ना? तो तत्पदेन अत्र काव्यस्य ग्रहणं किमर्थं भवद्भिः कृतं? यतोहि पूर्वपरामर्शः तत्र जातः अथवा प्रक्रान्तपरामर्शः जातः। अनुभूतपदार्थः कथं भवति? यथा भवन्तः उदाहरणं पश्यन्तु, काव्यादिषु भवति तां स्मरामि, तां चिन्तयामि, तां चिन्तयामि सत्तं मयि सा विरक्ता इति यत् अस्ति, तर्हि तत्र ताम् इति पदेन कां चिन्तयामि? यस्याः विषये प्राक् तस्य अनुभवः वर्तते, यस्यां रतिः तस्य वर्तते, तर्हि साक्षात् सः ताम् इति पदेन उपस्थापनं करोति। तर्हि सः पदार्थः पूर्वानुभूतः पदार्थः वर्तते। इदानीं पूर्वं कस्याश्चित् नायिकायाः वर्णनं तु न कृतं, तर्हि तत्र पूर्वपरामर्शः नास्ति। समझ रहे हैं ना आप? कि हम ऐसा भी प्रयोग करते हैं ना कि जब हम सीधे बोल देते हैं कां वदामि, तां स्मरामि, तं सूचयामि। अभी तं सूचयामि अर्थात उससे संबंधित कोई अनुभव आपका पूर्व में है, तो आप उसके बारे में बात कर रहे हैं। अभी भर्तृहरि
नायिका वहाँ पर जो पूर्व अनुभव है उसके आधार पर उन्होंने एक पद्य वहाँ कहा। उसके पहले कोई ऐसे नायिका का वर्णन कर देते वो, फिर वो बोलते ताम, तो हम वहाँ बोलते पूर्व परामर्श, है ना। लेकिन वो तो सीधे ही बस शुरुआत ही यहाँ से कर रहे हैं, ताम चिंतयामि सततं मयि सा विरक्ता तर्हि वयं तु न जानीमः किन्तु तेन तत्तु अनुभूतमस्ति। अतः तत्र तत्पदेन कस्य ग्रहणम्, अनुभूतपदार्थस्य ग्रहणं करणीयम्। ऐसा प्रयोग हम हिंदी में भी करते हैं कि नहीं, है ना, वो सब जानता है। एवं तर्हि किम् अत्र प्रसिद्धार्थः यथा प्रायः ईश्वरस्य स्तुतिं वयं कुर्मः, अथवा यथा भवन्तः वदन्ति सा मां पातु, सा मां पातु सरस्वती भगवती इति भवन्तः वदन्ति। तर्हि अत्र भवन्तः यत् वदन्ति सा इत्युक्तौ का, तर्हि प्रसिद्धार्थः अस्ति यत् सा सरस्वती एव वर्तते। इदानीम् अत्र तु सरस्वती पदेन अपि उल्लेखः वर्तते काव्ये, किन्तु यत्र उल्लेखः नास्ति तत्रापि भवन्तः अवगन्तुं शक्नुवन्ति। यथा शिवस्य स्तुतौ क्वचित् केवलं वर्णनं कृतमस्ति यत् यः जगतः संहारं करोति तस्मै नमः एवम् उक्तं चेत् भवन्तः जानन्ति न तस्मै इति पदेन कस्य अध्याहारः, शिवस्य, यतोहि तस्यैव प्रसिद्धिः वर्तते यत् सः संहारकः देवः वर्तते, यः विश्वं पालयति। तत्र भवन्तः साक्षात् विष्णुः इति विचिन्तयन्ति। किमर्थं तत्र कश्चन सः इति अथवा तं तस्मै यदि वक्ष्यति चेत् भवन्तः झटिति तत्र अवगच्छन्ति। तर्हि इदानीं तत्पदस्य अर्थं ज्ञातवन्तः, एतत् सर्वं ज्ञातव्यं। यदा तत्र प्रदर्शनं भवति तर्हि प्रश्नाः कुतश्चित् अपि भवेयुः, भवन्तः उत्तरं दातुं समर्थाः भवेयुः, तादृशम् अस्माभिः पठनीयं। समझा है? समझा, जो जहाँ जब नहीं समझता है तो उसी समय पूछो। पूर्व परामर्श अथवा प्रक्रांत परामर्श। पूर्व परामर्श इत्युक्तौ यस्य वयम् इदानीं वर्णनं कुर्वन्तः स्मः अथवा यस्य विषये इदानीं चर्चा प्रचलति, अग्रे तस्य नामोल्लेखं न कुर्मः, तत्पदेन तस्य व्यवहारं कुर्मः। यथा मया उच्यते, यथा धीरजः न, धीरजः कार्यशालायां पठितुम् आगतवान्, सः सम्प्रति काव्यलक्षणं पठति। मया पुनः धीरजः इति न उक्तः, सः इति उक्तः। तर्हि अत्र सः इत्यनेन भवान् कस्य ग्रहणं करिष्यति? धीरजपदार्थस्य एव न तु सतीशस्य अथवा न जितेन्द्रस्य। किमर्थं? यतोहि पूर्वस्मिन् वाक्ये भवतः ग्रहणमासीत्। अतः अत्र सः इत्यनेन पूर्वपरामर्शः प्रक्रान्तपरामर्शः इति वयं वदामः। तर्हि यथा अत्र काव्यप्रकाशे वयं पश्यामश्चेत् आदौ काव्यं यशसे अर्थकृते इति सर्वम् उक्तमस्ति, इत्युक्ते काव्यविषयिणी चर्चा आरब्धा। अग्रे मम्मटः पुनः एतत् न वदति यत् काव्यम् अदोषौ इति न उक्तं तेन, किमुक्तं? तददोषौ। तर्हि अत्र तत्पदेन काव्यस्य ग्रहणं कर्तव्यम् इति अस्माभिः ज्ञातं। स्पष्टम्? अहम् अतिविस्तरेण सर्वं वदन्ती अस्मि, चेदपि क्वचित् क्लेशः वर्तते चेत् वक्तव्यम्। अत्र काव्यम् इति सिद्धार्थे लंबोदर पीताम्बर एतादृशी पदानामपि कुत्र? अत्र यथा पश्यतु, भवान् वदति यत् विघ्नविनाशकाय नमः, तस्मै विघ्नविनाशकाय नमः एवं भवता उक्तं। तर्हि इदानीं तस्मै इत्यत्र कस्य ग्रहणम्? अत्र भ्रान्तिः न भवति। किमर्थं न भवति? यतोहि वयं जानीमः विघ्नविनाशकः देवः कः भवति? गणेशः। तत्र लम्बोदरस्य, गजाननस्य, गणेशस्य यत्किमपि भवान् ग्रहीतुं तत्र शक्नोति। तर्हि ये प्रसिद्धार्थाः सन्ति यत्र लोके ते तस्मिन्नेव अर्थे रूढाः सन्ति, अथवा तासां क्रियाः सर्वेपि जानन्ति। यथा इदानीं मया शिवस्य उदाहरणं दत्तं, तर्हि सर्वे जानन्ति यत् पालकः देवः विष्णुः भवति, पुनः तत्र संहारकः शिवः इति पुराणेषु प्रसिद्धमस्ति। अतः तत्र अस्माकं भ्रान्तिः न भवति। तर्हि सर्वेषां देवानां तथैव
सिद्धार्थः कः भवति? एवम् अनन्तरम् अत्र काव्यम् इति भवति विशेष्यपदं। विशेषणभावं भवन्तः प्रायः जानन्ति। विशेष्यपदं भवति। शब्दार्थौ काव्यं, काव्यं न शब्दार्थौ काव्यं, शब्दार्थौ इति विशेष्यपदं भवति इति वदामः। किमर्थं? यतोहि अग्रे विशेषणानि अस्येव सन्ति। शब्दश्च अर्थश्च शब्दार्थौ इति एतद् भवति विशेष्यपदम्। अस्य विशेष्यपदस्येव अग्रे विशेषणानि उक्तानि। इदानीं लक्षणम् एतावदेव, शब्दार्थौ काव्यम्। यदि मम्मटस्य मूलं लक्षणस्य मूलं पश्यामश्चेत् एतावदेव वर्तते, शब्दार्थौ काव्यम्। इदानीं प्रश्नः, कीदृशौ शब्दार्थौ काव्यम्? तत्र तेन उक्तम् अदोषौ। प्रथमं विशेषणं किम् उक्तं तेन? अदोषौ। तर्हि अदोषौ शब्दार्थौ काव्यम् इति। द्वितीयं विशेषणं तेन उच्यते सगुणौ। शब्दार्थयोः विशेषणं वर्तते, अतः अत्र द्विवचनमेव सर्वत्र उच्यते। एतद् भवन्तः जानन्ति एव। किम्? कः नियमः अस्ति विशेष्य विशेषण सम्बन्धे? यल्लिङ्गं यद्वचनं या विभक्तिः विशेषस्य तल्लिङ्गं तद्वचनं सा विभक्तिः विशेषणस्यापि। तर्हि अत्र शब्दार्थौ इति विशेष्यपदं, तस्य विशेषणानि दीयन्ते। अतः शब्दार्थौ इति द्विवचने वर्तते, अतः विशेषणानि अपि द्विवचने कथ्यन्ते। ज्ञातं? तर्हि शब्दार्थौ काव्यं, तत् अर्थात् काव्यं शब्दार्थौ काव्यं। कीदृशौ शब्दार्थौ? अदोषौ शब्दार्थौ काव्यं, सगुणौ शब्दार्थौ काव्यं। पुनः अनलङ्कृति पुनः क्वापि। तर्हि अनलङ्कृति न अलङ्कृतिः, न अलङ्कृतिः अनलङ्कृतिः इति भवति। तस्य द्विवचनं क्रियते चेत् अनलङ्कृति इति द्विवचनं। पुनः क्वापि इत्युक्तौ क्वचित् अलङ्कारः स्यात्, न स्यात् चेदपि काव्यत्वहानिः न भवति। किमर्थं न भवति? तस्य कारणमपि मम्मटेन उक्तमस्ति। तत्र रसस्य प्राधान्यं वर्तते। अतः रसस्य प्राधान्यात् यत्र अलङ्कारः न दृश्यते तत्रापि काव्यत्वस्य हानिः न भवति। इत्युक्तौ तत्रापि काव्यत्वं तु भवति एव। कहने का क्या तात्पर्य है कि अलंकार हो, ठीक है, किंतु न हो तब भी यदि वहाँ रस की प्रधानता है तो काव्यत्व की हानि नहीं होगी। अर्थात वो जो रचना है उसे हम काव्य कहेंगे, इसलिए क्योंकि उसमें रस की प्रधानता है। यद्यपि वहाँ अलंकार नहीं है तथापि रस का प्राधान्य होने से उसे हम काव्य की श्रेणी में रखेंगे। ये मम्मट ने कहा। यथा मया उक्तम्, अस्य लक्षणस्य वैशिष्ट्यं किं भवति? अदोषौ शब्दार्थौ भवन्ति, पुनः सगुणौ तथा स्यात् गुणयुक्ताः शब्दार्थाः एव भवन्ति। किन्तु अलङ्कारविषये मम्मटस्य वैशिष्ट्यं किं? यत् तेन तात्विकी स्थितिः प्रदर्शिता। पूर्वाचार्याः केचन तत्र अपरिहार्यतां तत्र स्थापितवन्तः। अवश्यम् अलङ्काराः स्युः एव। यदि अलङ्काराः न सन्ति चेत् काव्यत्वमपि तत्र नास्ति। किन्तु अनेन तादृशं न वर्णितम्। अत्र नयः बहवः अर्थाः भवन्ति, प्रायः षडर्थाः भवन्ति। तत्र अत्र न अलङ्कृतिः इत्यस्य को अर्थः? ईषदर्थे प्रयुक्तमस्ति। नयः षडर्थाः के भवन्ति जानन्ति वा? ईषद् इत्युक्तौ किञ्चित्, न्यूनम्, अल्पम् इत्युक्तौ तत्र बहूनि काव्यानि सन्ति अथवा सम्पूर्णे प्रबन्धे क्वचित् अलङ्कारः वर्तते, उत्तमं नास्ति चेदपि यदि रसस्य प्राधान्यं वर्तते चेत् काव्यं तत्र भवति, काव्यत्वस्य हानिः न जायते। तर्हि अत्र नयः, ये जो न हम प्रयोग करते हैं ना, इसके 6 अर्थ होते हैं। अभी वो नहीं, वो फिर एक अलग विषय हो जाएगा।
लेकिन यहाँ पे किस अर्थ में नए का प्रयोग किया है? जैसे अभाव में एक अर्थ होता है, अभाव होता तो क्या होता? बिल्कुल अलंकार नहीं, अलंकार शून्यत्वम, ऐसी स्थिति होती, किंतु अलंकार शून्यत्वम मम्मटेन न उच्यते। ज्ञातम्? तर्हि अत्र ईषदर्थे नयः प्रयोगः कृतः वर्तते। आप कुछ पूछ रहे? तर्हि एतावत् अस्माभिः ज्ञातम्। एक मिनिट्। हाँ, सम्प्रति इत्थं पश्यामश्चेत् तत्र उदाहरणमपि दत्तमस्ति मम्मटेन, उदाहरणं पश्यामः। नय इत्यस्य षडर्थाः भवन्ति। हाँ, तत्सादृश्यं तदन्यत्वं तदल्पत्वं विरोधिता अप्राशस्त्य अभावश्च नयार्थाः च प्रकीर्तिताः। प्रकीर्तिताः। एते षडर्थाः भवन्ति। एवं पश्यामश्चेत् तत्र मम्मटेन लक्षणे तु रसस्य उल्लेखः न कृतः, किन्तु वृत्तौ तेन उच्यते रसस्य प्राधान्यात् काव्यत्वस्य हानिः न भवति। वस्तुतः विश्वनाथः अस्मिन् विषये अपि कथयति, यत्र रसपदस्य अत्र उल्लेखः एव न वर्तते। तर्हि तस्मिन् विषये वयं क्रमेण आगच्छामः। एतत् भवद्भिः ज्ञातम्, अस्मिन् विषये यत् उदाहरणं प्रदत्तमस्ति काव्यप्रकाशे, तत् किम् उदाहरणं दत्तमस्ति? यः कौमारहरः स एव उदरः यत्र क्षपास् ते जोन्मुखीत मालती सुरभय प्रभाकदम्बारिदाः साचेवास्मि तथापि तत्प्रसुरतः व्यापारलीलाविधौ रेवारोदसि वेचसि तद्भवे चेतः समुत्कण्ठते। तर्हि भवन्तः उदाहरणं स्मरन्ति इति उत्तमं। सामान्यः अर्थः कः इत्यपि कदाचित् जानन्ति एव। काचित् नायिका वर्तते, सा वदति अहं सैव अस्मि, एतत् नद्याः तटमपि तदेव वर्तते, पुनश्च सर्वमपि यः परिवेशः अस्ति सः अपि तादृशः एव अस्ति, सः मम नायकः, मम वरः, मम पतिः, सोऽपि स एव। पुनः तेन यः प्रागपि आचरितं तत्सर्वम् अनुभूतमेव अस्ति चेदपि तं दृष्ट्वा पुनः अस्मिन् परिवेशे मम चेतः समुत्कण्ठते, इत्युक्तौ पुनः तेन सह रमणं कर्तुं मम इच्छा भवति इति सा वदति। तर्हि शृङ्गाररसस्य वर्णनम् एतत् भवति। अत्र नास्ति कश्चन अलङ्कारः इति कथयति मम्मटः। अत्र अलङ्कारविरहत्वेपि न काव्यत्वहानिः इति तेन अग्रे वृत्तौ सूचितं। तस्य कथनं किमस्ति? अत्र शृङ्गाररसस्य प्राधान्यं वर्तते, तस्मात् वयम् अत्र काव्यस्य स्थितिं पश्यामः, इत्युक्ते अत्र काव्यत्वं वर्तते। अस्मिन् लक्षणे यदुक्तं अदोषौ शब्दार्थौ सगुणावननकृती पुनः क्वापि, तर्हि अत्र यद्यपि अनलङ्कारः, अलङ्कारस्य स्थितिः न दृश्यते चेदपि अत्र रसस्य प्राधान्यवशात् वयं काव्यत्वम् अङ्गीकुर्मः। इतोपि उत्तमकाव्यस्य उदाहरणम् एतत् भवति। तर्हि ईदृशम् उक्त्वा मम्मटः स्वपक्षं कथयति। एतत्तु भवन्तः जानन्ति एव यत् विश्वनाथः परवर्ती वर्तते। मम्मटस्य कालः प्रायः एकादशशताब्दी इत्यपि उच्यते। विश्वनाथस्य तु प्रायः 14 शताब्दौ वर्तते इति कथ्यते। तर्हि महान् भेदः अस्ति मध्ये। तत्र बहवः आचार्याः जाताः, काव्यप्रकाशस्य टीकाः जाताः, तत् सर्वम् अधीत्य विश्वनाथेन किमपि उक्तमस्ति तद् वयं द्रक्ष्यामः। तर्हि एतत् मम्मटस्य लक्षणं सामान्यरूपेण भवन्तः ज्ञातवन्तः। तत्र तत्पदस्य विशिष्टमर्थं वयम् अवगतवन्तः। अग्रे अत्र विशेषार्थं वयं पश्यामः। तर्हि एवम् अस्य लक्षणं दृष्ट्वा वयं काव्यस्य 6 भेदान् वक्तुं शक्नुमः। प्राग् वयं वक्तुं शक्नुमः काव्यं द्विविधं, सरसं भवेत् अथवा नीरसं भवेत्। नीरसमपि भवति, यतोहि अनलङ्कृती पुनः क्वापि इति उक्तमस्ति। तर्हि क्वचित् अलङ्कारः न भवेत् इत्यपि अस्ति एव। पुनः केचन आचार्याः तु अलङ्कारम् एव तत्र काव्यस्य आत्मतत्त्वं स्वीकुर्वन्ति।
तर्हि रसस्य स्थितिं तु ते न तत्र आलोचयन्ति, प्रकारान्तरेण आलोचितमेव अस्ति, किन्तु लक्षणदृष्ट्या वयं पश्यामः। तर्हि मम्मटस्य लक्षणं पश्यामः, इतोपि अन्येषाम् आचार्याणां लक्षणं पश्यामः चेत् तत्र वक्तुं शक्नुमः काव्यमेव षड्विधं भवितुं शक्यते। कथं चेत् अलङ्कारस्य स्थितिं काव्ये यदा पश्यामः तत् विशिष्य यत्र अस्फुटलङ्कारः, यथा अत्र यदि कश्चन अलङ्कारं सूचयति चेत् मम्मटस्य उत्तरं स्यात् यत् अलङ्कारः स्यात् किन्तु स्फुटः नास्ति। स्फुटः नाम स्पष्टं, अत्र स्पष्टतया न सूच्यते। तो कभी क्या होता है कि झटिति देखते ही हम समझ में आता है यहाँ अनुप्रास है, यहाँ यमक है, यहाँ उत्प्रेक्षा है ना। लेकिन कभी ऐसा होता है कि बहुत उसको उसका पठन करने के बाद, श्रवण करने के बाद हमें समझ आता है कि यहाँ पे ये अलंकार है। तो वहाँ अलंकार की स्थिति कैसी हो गई? अस्फुट, अस्पष्ट है, एकदम स्पष्टतया अलंकार तो नहीं था सामने। और जैसा कि हमने अभी पिछली कार्यशाला में भी देखा कि अलंकार कवि जो होते हैं, जो सहज कवि है, जो जिनकी प्रतिभा है जन्मजात, वो ये अलंकारों की योजना करते नहीं बैठते हैं, तो उनका स्वतः काव्य स्फूर्त हो रहा है, वो उनकी लेखनी चल रही है ना। लेकिन उसमें फिर कोई अलंकार सहज रूप से आ जाते हैं, उनका अन्वेषण अनुसंधान दूसरे सहृदय कर लेते हैं, है ना। ये भी हो सकता है कि कोई अलंकारों की विशिष्ट योजना करके ही काव्य को रच रहा हो, जैसे चित्र काव्य आदि में होता है। वहां तो कवि ये सारे शब्द ला ही इसीलिए रहा है कि वहां की अलंकार की उपस्थिति हो सके, विशेष रूप से शब्द अलंकार है ना। यदि उसे अनुप्रास की छटा बिखेरनी है तो वो ऐसे ही शब्दों को ढूंढेगा, है ना। तो कभी ये प्रयत्न पूर्वक होता है, कभी सहज होता है, ठीक है। तो उसी के आधार पर तो काव्य के भेद हुए हैं, और राजशेखर की जो प्रतिभा के भेद बता रहे हैं या जो कवि के भेद बता रहे हैं, उसपे वो इसी आधार पर तो भेद कर रहे हैं। कोई सहज कवि है, उसकी प्रतिभा कैसी है, वो आहार्या नहीं है, उसकी अपने जन्म के साथ ही उसे प्राप्त हुई है, तो वो उस विषय को भी कभी देखेंगे। तो अभी अस्फुटालंकार है, रसयुक्त काव्य है, लेकिन अलंकार की स्थिति कैसी है? अस्फुट। द्वितीयं किं भवितुं शक्यते? यत्र अलंकारः अस्ति पुनश्च तत्र स्फुटः अपि अस्ति, दृष्ट्वा एव ज्ञातुं शक्यते यत् तत्र अयम् अलंकारः। और तृतीया स्थिति का भवति? अलंकार शून्यत्वम्, यत्र अलंकारस्य स्थितिः एव नास्ति, रसः वर्तते, रसानुभूतिः तत्र जायते, किन्तु अलंकारस्य स्थितिः अस्फुटः, स्फुटः अथवा शून्यता स्यात् अलंकारस्य। अनन्तरं नीरसे अपि एतानि एव एताः एव स्थितयः भवन्ति। काव्ये तत्र रसस्य स्थितिः न दृश्यते एव, रसानुभूतिः न जायते, किन्तु अलङ्काराणां स्थितिः दृश्यते, क्वचित् अस्फुटरूपेण, क्वचित् स्फुटरूपेण, क्वचित् शून्यरूपेण। तर्हि एतत् पश्यामश्चेत् एतत् तु वस्तुतः काव्ये अस्माकं काव्यस्य यः निकषः अस्ति तत्र न आयाति, अलङ्कारः अपि नास्ति, रसस्यापि स्थितिः न दृश्यते। यथा वयं सामान्यं यत् किमपि वदामः, तदपि रसः, हाँ, सतीशः आगच्छति, दिनेशः गच्छति, शेखरः पठति, एतत् सर्वं किमस्ति? अलङ्कारः अपि नास्ति, रसस्यापि स्थितिः न दृश्यते। तर्हि तत्तु तादृशं किमपि भवति, इत्युक्ते शब्दानाम् उच्चारणमस्ति, श्रवणं भवति, किन्तु तत्र काव्यपदार्थः अस्ति वा इति तु वयं वक्तुं न अर्हामः। किन्तु एवं मम्मटदृष्ट्या पश्यामश्चेत् अलङ्कारशून्यत्वे सत्यपि यदि रसस्य स्थितिः दृश्यते चेत् तत्र काव्यत्वं वर्तते एव। अत्र तु अस्ति एव, अत्रापि अस्ति, अत्रापि अस्ति एव। तत्र तु केचन ये अलङ्कारवादिनः आचार्याः सन्ति, तेषां मते अत्रापि काव्यत्वं दृश्यते, यतोहि ते तु अलङ्कारस्य एव माहात्म्यं प्रदर्शयन्ति, किन्तु मम्मटदृष्ट्या तु न भविष्यति, यतोहि तत्र तु रसस्य एव प्राधान्यं तेन उच्यते। तर्हि आहत्य किं वक्तुं शक्नुमः? यत्
रसदृष्ट्या काव्यस्य वयं षड्भेदान् द्रष्टुम् अर्हामः। तत्र मम्मटानुगुणं त्रिषु स्थलेषु तु निश्चयेन काव्यस्य स्थितिः भवति। केचन आचार्याः काव्यप्रकाशस्य ये टीकाकारः सन्ति ते भिन्नं भिन्नमपि तत्र आलोचितवन्तः। ते तत्रापि प्रदर्शयन्ति मम्मटमते एव। तर्हि तत् अन्यः विषयः भवति, सः अन्यः विषयः। तर्हि तस्मिन् विषये अन्यत्र कदाचित् अन्यस्मिन् दिवसे पठामः। अद्य तु प्राक् लक्षणविषये एव सर्वं चर्चयामः। तर्हि एतत् भवद्भिः ज्ञातं के षड् भेदाः संभवन्ति। अधिकाधिक यही 6 भेद हो सकते हैं रस और अलंकार की स्थिति को देखकर। एतत् स्पष्टं स्यात्? आचार्याः, हाँ। यत्र अस्मिन् काव्ये यदि रसस्य प्राधानता वर्तते चेत् एवमपि ज्ञानं भवति यत् मम्मटः रसवादी एव वर्तते। आचार्यः हाँ, आचार्यः। वस्तुतः पश्यतु, रससम्प्रदायस्य किञ्चित् ध्वनिमेव काव्यस्य आत्मतत्त्वं सः अङ्गीकरोति। हाँ। विश्वनाथस्य एतदेव कथनं। किन्तु वस्तुतः तेन अनन्तरं ध्वनेः भेदाः उक्ताः। तत्र वस्तुध्वनि, अलङ्कारध्वनि, रसध्वनिः इत्युक्तं। तत्रापि रसध्वनेः एव प्राधान्यम् इति तेन सूचितमेव। पुनश्च सः किं वदति? रसश्च मुख्यः, मुख्यार्थः अतिर्दोषः, रसश्च मुख्यः इत्युक्तौ तन्मते अपि रसस्येव मुख्यत्वं वर्तते। विश्वनाथस्य एतदेव कथनम् इति। सोऽपि तत्र रसमेव मुख्यार्थरूपेण अङ्गीकरोति चेत् तत्र काव्यलक्षणे रसस्य उल्लेखमेव न करोति। ईदृशं किमर्थं लक्षणं कृतवान्? न। तर्हि वस्तुतः पश्यतु, ध्वनिः इत्युक्तौ तत्र उक्तमस्ति रसस्तु स्वप्नेपि न वाच्यः, सर्वदा व्यङ्ग्यः एव। तर्हि मम्मटेन वस्तुतः रसध्वनेः एव माहात्म्यं प्रदर्शनीयं। किन्तु अलङ्कारेषु अपि ध्वनिः भवति, इत्युक्ते अलङ्कारवशादपि ध्वनिः भवति। पुनः वस्तुना अपि व्यज्यते इति सर्वं तेन बोधनीयं। तत् प्राक् तेन काव्यस्य सामान्यस्वरूपम् उक्तं। पुनः तत्र उत्तमकाव्यं यदा सः वर्णयति तदानीम् एतत् सर्वं सः विवेचयति। पुनः व्यञ्जनायाः यदा चमत्कारं प्रदर्शयति तत्र सः कथयति। यतोहि वस्तुतः अलङ्कारानपि वयम् एवम् उपेक्षितुं न शक्नुमः। यतोहि तेषां स्थितिः काव्ये प्रायः भवति। अतः पुनः पूर्व आचार्याः यदि एतावत् सर्वं वर्णितवन्तः तर्हि तत्रापि तेन अवधानं दातव्यमेव। अतः विश्वनाथस्य इत्थमेव तत्र दूषणं वर्तते। तर्हि तत् क्रमेण वयम् आगच्छन्तः स्मः तत्रैव। तर्हि एतावत् भवद्भिः अवगतम् इति अहं चिन्तयामि। कः समयः जातः? इतोपि अग्रे इदानीं चलेत् अथवा मध्ये किञ्चित् विरामः अपेक्षितः? तर्हि दोषपदे ये त्रयः दोषाः